सर्वेभ्यः श्रोतृभ्यः मम राधावल्लभस्य अभिवादनम्। साम्प्रतिके काले तावत् भारतीय ज्ञानमीमांसायाः डिण्डिमनादः सर्वत्र श्रूयते। भारतीय ज्ञान परंपरां भारतीय ज्ञानमीमांसां वा आश्रित्य तेषु विश्वविद्यालयेषु महाविद्यालयेषु अन्यत्र वा संस्थासु संगोष्ठ्यः परिसंवादाः परिचर्चाः व्याख्यानानि वा आयोज्यन्ते। महानयम् उपक्रमः स्वागतार्हः उपक्रमः वर्तते, किन्तु भारतीय ज्ञानमीमांसासु प्रत्येकं शास्त्रम् अनुबन्धचतुष्टय विचारपुरस्सरं प्रवर्तते। अतएव भारतीय ज्ञानमीमांसायां भारतीय ज्ञानपरम्परायां वा अनुबन्धचतुष्टय विचारः इदं प्रथमतया करणीयः। तद्विहाय भारतीय ज्ञानमीमांसाम् आश्रित्य यत्र यत्र विमर्शाः जायन्ते तत्र इयम् इष्टापत्तिर्भवति यत् अनुबन्धचतुष्टयं न विचारितं, विचारश्च आरब्धः। अत्र अनुबन्धाः के स्युः, अनुबन्धचतुष्टयं किं स्यात् इति विचारः न कृतः, मीमांसा चर्चा च आरब्धा। अतएव प्रथमः पदक्षेपः न कृतः, प्रथमे ग्रासे मक्षिकापातः सञ्जातः इति काचन इष्टापत्तिर्भवति। अतएव मया अनुबन्धचतुष्टयं किं भारतीय शास्त्रपरम्परायां भारतीय ज्ञानपरम्परायां वा इति विचारः विमर्शो वा विधीयते। अनुबन्धचतुष्टयस्य चतुर्णां पदार्थानां स्वरूपम्, अनुबन्धचतुष्टयस्य किं वैशिष्ट्यं, का च आवश्यकता इति प्रश्न अधिकृत्य अत्र किञ्चित् मया प्रस्तूयते स्वकीयं मन्तव्यम्। अनुबन्धचतुष्टयं नाम किम् इति इदं प्रथमतया विचारणीयम्। अनुबन्धस्य चतुष्टयम्, अनुबन्धचतुष्टयम्। चतुष्टयं नाम किम्? चत्वारो अवयवाः यस्य इति चतुष्टयम्। अनुबन्धस्य चतुष्टयम्, अनुबन्धचतुष्टयम्। अत्र उत्तरपदप्रधानस्तत्पुरुषसमासः इत्यहं मन्ये। चतुर्शब्दात् तय प्रत्यये कृते चतुष्टय शब्दो निष्पन्नः। यथा द्वितयं तृतीयं तथैव चतुष्टयं। द्वयोः समूहः द्वितयं, त्रयाणां समूहः तृतीयं, चतुर्णां पदार्थानां समूहः चतुष्टयम् इति चतुष्टय शब्दस्य अर्थः। अनुबन्ध शब्दस्तत्र विशिष्य विचारम् अर्हति। अनुबन्धो नाम किम्? अनुबन्धानां चतुष्टयम् अथवा अनुबन्धस्य चतुष्टयम्, अनुबन्धचतुष्टयम्। तद् चतुष्टयं तु चतुर्णां पदार्थानां समूहः। तत्र चतुर्णां पदार्थानां पृथक् पृथक् विचारः करणीयः, किन्तु अनुबन्धस्य चतुष्टयी सा वर्तते। अतः अनुबन्धोऽपि विचारणीयो भवति इति। अनुबन्धो नाम किम्? अनु उपसर्गपूर्वकं बन्धधातोर्भावादौ घञ् अथवा कर्णे वा घञ् कृते अनुबन्ध शब्दो निष्पद्यते। अनु इति उपसर्ग पश्चात् वा अनुयायित्वं वा अनुगमनं वा अर्थं द्योतयति। अतएव पश्चात् यास्यन् बध्नाति इति अनुबन्धः। सततम् अनुवर्तते, निर्बन्धतया तस्य सातत्यं भवति इति। तत्र द्वौ अनुबन्धौ अनुबन्धशब्दे विचारणीयौ आवश्यकौ वा वर्तेते। तस्य अनुयायित्वं सततगामित्वं पश्चाद्वर्तित्वं तु भवत्येव, किन्तु बध्नाति समग्रां शास्त्रपरम्परां, काचन अन्वितिम् आपादयति। तादृशं तत्त्वम् अनुबन्धो नाम भवति इति। अनुबन्धस्वरूपम् अत्र वर्तते। इदानीं कोशग्रन्थेषु अनुबन्धविषये बहुशः विमर्शः विहितः।
दोषोत्पादेऽनुबन्धः स्यात् प्रकृतस्याविनश्वरे मुख्यानुयायिनि शिशौ प्रकृतस्यानुवर्तने इति अमरकोशे तृतीये काण्डे उक्तम्। दोषः यदि भवति तत्रापि अनुबन्धः कथ्यते। अनुबन्ध शब्देन दोषस्यैव सूचना दीयते। और प्रकृतस्य अविनश्वरत्वे और प्रकृतस्य नाशेपि अनुबन्ध शब्दस्य प्रयोगः क्रियते। पाणिनि व्याकरणे अनुबन्धाः ये भवन्ति तेषाम् उच्चरितप्रध्वंसो भवति। इति संज्ञानन्तरं तेषां लोपः भवति इति। लोपः अदर्शनं लोपः इति तत्र तदेव विनश्वरता इति पदेन सूच्यते। अनुबन्ध शब्दः पाणिनि व्याकरणे विशिष्टां कामपि कोटिं द्योतयति इति अनुबन्धस्य तत्र व्याकरणसम्मतः कश्चन विमर्शः भवति। मुख्यानुयायिनि शिशौ अनुबन्धः प्रयुज्यते। मुख्येन पित्रादिना सह कश्चन शिशुः याति, विवाहः भवति, शिशुः अनुबन्धं करोति यद् अहमपि तत्र नेयः, मामपि नयन्तु। मुख्येन पित्रादिना सह कस्मिंश्चित् उत्सवे शिशुः याति, तो शिशुः तत्र अनुबन्धः। तो मुख्यम् अनुयाति इति अनुबन्धः। तत्र पिता मुख्यः, शिशुश्च गौणः भवति। शिशुः पुत्रो वा पितुः अनुगमनं करोति, अतएव पुत्रः शिशुर्वा अनुबन्धो भवति। प्रकृतस्यानुवर्तने अनुबन्ध शब्दः प्रयुज्यते। प्रकृतम् अनुवर्तते यत् प्रासंगिकं विवेचनं विमर्शः वा भवति तस्य अनुवर्तनं सर्वत्र यः पदार्थः कुरुते सो अनुबन्धः इति। दोष विशेषाभ्यासेपि अनुबन्ध शब्दस्य प्रयोगो भवति। अनुबन्धादिकं दृष्ट्वा सर्वं कार्यं यथा क्रमम् इति धर्मशास्त्रेषु वचनं वर्तते। यत्र दोषः कश्चन भवति वा न वा इति विचारपुरस्सरम् आचरणं विधेयं तत्र अनुबन्धः भवति वा न वा इति दोषस्यार्थे अनुबन्ध शब्दस्य प्रयोगः। प्रकृतस्यानुवर्तनं मुख्यार्थः अनुबन्धस्य वर्तते। प्रक्रान्तस्य अनिवर्तनं प्रकृतस्यानुवर्तनम् इति लक्षणद्वयम् अनुबन्धे वर्तते। प्रकृतः यः विषयः वर्तते, विवेच्यो यः विषयः, तस्य अनुवर्तनम् अनुबन्धेन विधीयते। अनिवर्तनं तस्य प्रक्रान्तस्य अनिवर्तनं भवेत्, तस्य विषयान्तरो मा भूत् इति धिया सातत्येन विवेचनं प्रवर्तेत इति अनुबन्ध शब्दस्य तत्र आशयः अभिप्रायो वा तत्र सर्वस्मिन्नपि शास्त्र विवेचने संक्राम्यते इति शास्त्र परंपरा वर्तते। इदानीं बन्धे अपि अनुबन्ध शब्दस्य प्रयोगः भवति। अनुसरणे तु भवत्येव। आयुर्वेदे अनुबन्ध शब्दस्य विशिष्टः अर्थः भवति। शान्तज्वरोऽपि शोध्यः स्यात् अनुबन्ध भयान् नरः। ज्वरः शान्तः किन्तु अनुबन्धः तस्य स्यात्, पुनरपि रिकरेन्स् आवृत्तिस्तस्य स्यात्, अयमपि अनुबन्धः इति उच्यते आयुर्वेदे। एवं नाना वेदाः नाना अर्थाः भवन्ति अनुबन्धस्य। सानुबन्धः कथं न स्युः सम्पदो मे निरापदः इति रघुवंशे कालिदासस्य काव्ये उच्यते। मम सम्पदः सानुबन्धाः सन्ति, तत्र सातत्येन प्रवर्तन्ते मम सम्पदा वृद्धिं यान्ति इति अर्थे। अनुबध्यन्ते मम सम्पदः अनुयायिन्यो भवन्ति मम सम्पदः इति पश्चाद्भावि यत्किमपि भवति तदर्थे अनुबन्ध शब्दस्य प्रयोगः इत्थं भवति। श्रीमद्भगवद्गीतायां सातत्ये अनुयायित्वे च अनुबन्ध शब्दस्य विशिष्टः प्रयोगः 18 अध्याये विहितः। अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत् तामसमुच्यते इति 25तमे श्लोके 18 अध्याये तामसस्य कर्मणः स्वरूपं विवेचयन् भगवान् श्रीकृष्णः कथयति यत् अनुबन्धं क्षयं हिंसां पौरुषं च अनपेक्ष्य यदि किंचित् कर्म मोहात् समारभ्यते तर्हि तत् कर्म तामसं कर्म भवति। अविवेक पुरस्सरं बिना विचारं किंचित् कर्म सहसा आरभ्यते। अनुबन्धः कः भविष्यति, परिणामः कः भविष्यति, के दोषाः भविष्यन्ति,
किं तत्र अनुवर्तेत इति सर्वम् अविचार्य यदि कर्म क्रियते तर्हि तामसं कर्म भवति इति अनुबन्धशब्दस्यैव मुख्यतया आदौ अस्मिन् श्लोके प्रयोगः कृतः। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। सुखस्य लक्षणं सात्विकं सुखं, राजसं सुखं, तामसं सुखं। सात्विकं कर्म, राजसं कर्म, तामसं कर्म इति त्रिविधं कर्म विवेच्य श्रीकृष्णो भगवान् तत्र सुखस्य त्रैविध्यं प्रतिपादयति। अग्रे प्रारंभे अनुबंधे अनुयायित्वे च सातत्ये वा सुखं ददाति, किंतु परिणामे तत्र सर्वथा शुभो न भवति, मोहनं भवति, मोहावेशः तत्र भवति और निद्रालस्य प्रमादोत्थं भवति। तादृशं सुखं तामसं सुखम् उच्यते इति श्रीमद्भगवद्गीतायाम् अनुबन्धशब्दस्य विशिष्टः प्रयोगः इत्थं क्रियते। किन्तु अस्मिन् व्याख्याने अनुबन्ध चतुष्टयम् इति पदं वर्तते। केवलम् अनुबन्धो नास्ति, अनुबन्धस्य तु एवं एवं विधा अर्थाः नानार्थाः भवन्ति, किन्तु चतुष्टयं तत्र योजितं, तेन सीमितः अर्थः तस्य भवति, तो अर्थ संकोचो भवति। अनुबन्ध चतुष्टयं नाम किम्? अधिकारी विषय संबंध प्रयोजनानि अनुबन्ध चतुष्टयम् इत्येव प्रसिद्धार्थः। प्रायशः तस्मिन्नेव अर्थे अनुबन्ध चतुष्टयं प्रयोज्यम्। अनुबन्ध शब्दस्य नाना अर्थेषु कामं प्रयोगः काव्येषु वा शास्त्रेषु वा धर्मशास्त्रेषु भवेत्, किन्तु चतुष्टय पदयोजनेन सीमितः कृतः तस्य अर्थः। विशिष्टः अर्थः इदानीं सञ्जातः। चत्वारः ये अवयवाः सन्ति अनुबन्धस्य, त एव अनुबन्धचतुष्टयेन ज्ञायन्ताम् इति फलितार्थो भवति। अधिकारी विषयः संबन्धः प्रयोजनं च इति चत्वारः पदार्थः। एतैः किं भवति? एतेषां विवेचनं करणीयं। शास्त्रपरम्परायाः सामान्यतया अधिकारिणः के स्युः, विषयः कः स्यात्, संबन्धः कीदृशः स्यात्, प्रयोजनं च कीदृशं स्यात् इति चतुर्णां पदार्थानां विचारं कृत्वैव शास्त्रं प्रारब्धव्यम् इति आशयः अनुबन्धचतुष्टय विवेचनस्य वर्तते। प्रसिद्धः श्लोकः अत्र वर्तते। ज्ञातार्थं ज्ञातसम्बन्धं श्रोतुं श्रोता प्रवर्तते, ग्रन्थादौ तेन वक्तव्यः सम्बन्धः सप्रयोजनः। ज्ञातार्थः भवति, शास्त्रेषु विवेचितः वर्तते कश्चन अर्थः, तम् अर्थं श्रोतुं श्रोता प्रवर्तते, किन्तु तस्य सम्बन्धः किं स्यात्? प्रतिपादकेन प्रतिपाद्यस्य सम्बन्धः कीदृशः वर्तते, मम सम्बन्धः अनेन शास्त्रेण कीदृशः स्यात्? यः विवेचकः वर्तते वक्ता वा स्यात्, वक्ता वा वर्तते तस्य सम्बन्धः कीदृशः वर्तते, सः अधिकारी वर्तते, विशेषज्ञो वर्तते वा न वा इति सम्बन्धशब्दस्यापि अर्थः तत्र व्यापकः अर्थः ग्राह्यः। ज्ञातार्थं ज्ञातसम्बन्धं श्रोतुं श्रोता प्रवर्तते, ग्रन्थादौ तेन वक्तव्यः सम्बन्धः सप्रयोजनः। ग्रन्थस्य आदौ प्रयोजनसहितः सम्बन्धः स्पष्टीकरणीयः, विवेचनीयः। श्रोता कः वर्तते, अधिकारी कः वर्तते और ज्ञातार्थः शास्त्रे कः वर्तते इति विषयः अधिकारी इति तु विवेचनीयौ, किन्तु सम्बन्धः कः वर्तते, अस्य शास्त्रस्य अधिकारिणः सम्बन्धः, अस्य शास्त्रस्य विषयेण कः सम्बन्धः, अस्य शास्त्रस्य यः वक्ता प्रतिपादकः वर्तते, विवेचिता वर्तते, तेन कः सम्बन्धः इति सम्बन्धशब्दस्य नानार्थाः मया गृह्यन्ते इति सम्बन्धशब्दस्य अत्र महती सांकेतिकता सार्थकता च वर्तते। प्रयोजनं तु सर्वत्र वक्तव्यमेव। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते इति उक्तेः प्रयोजनम् अवश्यमेव शास्त्रस्य प्रतिपादनीयं। प्रयोजनं यदि प्रतिपाद्यते तर्हि
कस्य प्रयोजनं यत् शास्त्रं वर्तते तस्य प्रयोजनं शास्त्रे किं किं वर्तते इति विषयः प्रतिपादनीयः कस्य कृते प्रतिपाद्यते इति अधिकारिणो विवेचनम् अवश्यम् एतेषां सम्बन्धः परस्परं कीदृशः स्यात् इति विवेचनमपि तत्र करणीयम् अतएव अधिकारी विषयः सम्बन्धः प्रयोजनम् इति चतुर्णां पदार्थानां अनुबंध चतुष्टये सर्वेषामेव विवेचनं करणीयं केवलं प्रयोजनमात्र प्रतिपादनेनापि तत्र वस्तुतः प्रयोजनं न सिद्ध्येत चतुर्णामेव विवेचनं करणीयम् अत्र सर्वत्र जीवने अनुबंध चतुष्टय विवेचनं संश्लिष्टं वर्तते यद्यत् कर्म अस्माभिः क्रियते यद्यपि अस्माभिः प्रायशः सामान्यतया यद्यत् कर्म क्रियते तस्य अनुबन्धादिकं नैव विचार्यते मया प्रातः स्नानं करणीयं किन्तु अनुबन्धचतुष्टयं स्नानस्य कर्मणः किं वर्तते इति विचारम् अहं नैव करोमि यतोहि अनुबन्धचतुष्टयं तत्र ज्ञातम् अनुबन्धचतुष्टयं तत्र अहम अधिकारी अहम स्नानं करोमि स्नानस्य मम अधिकारः वर्तते कर्तव्य अधिकार शब्दः अत्र अधिक्रियते अस्मिन् इति अधिकारः यस्मिन् कर्मणि कश्चन नियुज्यते अधिक्रियते तत् कर्म तस्य अधिकारः भवति स्नाने अहम नियोजितः धर्मशास्त्रेण वा नियोजितः स्वेच्छया वा नियोजितः स्नाने मम अधिकारः वर्तते इति स्नातुम् अहम अधिकृतः अतएव अधिकारी अहम वर्ते स्नानस्य विषयः स्नानमेव वर्तते और प्रयोजनं और संबंधः इत्यपि तत्र विचारणीयः यदि स्नानं न क्रियते तर्हि अकरणे प्रत्यवायः स्यात् अशुचिता स्यात् एवं मम संबंधः अनेन स्नानेन कर्मणा वर्तते इति सर्वं ज्ञातं वर्तते अतएव पृथक्तया विचारो न विधीयते तत्र परोक्षतया अनुबन्धचतुष्टयम् अस्माकं मानसे संश्लिष्टं वर्तते यतोहि प्रयोजनम् अविज्ञाय कोऽपि नैव प्रवर्तते यदि प्रयोजनं वर्तते तर्हि अधिकारी विषयः सम्बन्धोऽपि तत्र वर्तते एव किन्तु सामान्यतया सर्वथा ज्ञातं वर्तते अतएव स्नानात् पूर्वमहं किम् अनुबन्धचतुष्टयं स्नानस्य कर्मणः वर्तते इति विचारं नैव करोमि एवमेव जीवनस्य सर्वेषु कर्मसु सर्वेषु क्षेत्रेषु अनुबन्धचतुष्टयं श्लिष्टं वर्तते क्वचित् पृथक् विचारः क्रियते क्वचित् पृथक् विचारो न क्रियते किन्तु शास्त्रपरम्परायां तु विचारः अनुबन्धचतुष्टयस्य विशिष्य महत्त्वम् अर्हति तत्र यतोहि अत्यन्तमेव महनीयं स्वरूपम् अनुबन्धचतुष्टयस्य वर्तते सर्वत्र अस्य विनियोगः कर्तुं शक्यते किन्तु केचन पूर्वपक्षिणः अत्र प्रत्यवतिष्ठन्ते पूर्वपक्षी यदि कथयति यत् का आवश्यकता अनुबन्धचतुष्टयस्य स्नानं मया करणीयं विना विचार्य अनुबन्धचतुष्टयम् अहं स्नानं यथा करोमि तथैव मया अध्ययनं करणीयं मया वेदान्तस्य अध्ययनं करणीयम् अहं करोमि तत्र का बाधा अनुबन्धचतुष्टयम् अहं नैव चिन्तयामि इति पूर्वपक्षी कथयति तस्य एतत् कथनं वर्तते यद् किमपि नैव सिद्ध्यति अनुबन्धचतुष्टय विचारेण इति तस्य प्रथमा विप्रतिपत्तिर्वर्तते यद् अनुबन्धचतुष्टय विचारे कृते किं स्यात् शास्त्रं मया यद्यद् अध्येतव्यं तस्य अध्ययनम् अहं करोमि अनुबन्धचतुष्टयं मया अस्य शास्त्रस्य ज्ञातं वा न ज्ञातं वा मम तस्मिन् शास्त्रे रुचिर्वर्तते अहं सांख्यशास्त्रं मीमांसाशास्त्रं काव्यशास्त्रं वा अध्येतुम् इच्छामि तस्य अध्ययनम् अहं करोमि अहम् अस्य शास्त्रस्य अधिकारी कः वर्तते विषयः कः वर्तते सम्बन्धः कः वर्तते प्रयोजनं किं वर्तते इत्यादिकं ज्ञातुं नैव इच्छामि मम साक्षात् तस्मिन् प्रवेशः भवेत् मया तत्र मम तत्र अभिनिवेशः वर्तते अहं तु करिष्यामि इति यदि पूर्वपक्षी कथयति तर्हि इयम् एका विप्रतिपत्तिर्भवति द्वितीया विप्रतिपत्तिरित्थं भवति यत् अनुबन्धचतुष्टयस्य विचारः यदि प्रतिशास्त्रं प्रतिज्ञानमीमांसा क्रियते तर्हि अस्य अनुबन्धचतुष्टय विचारस्य अनुबन्धचतुष्टयं किं स्यात् इति प्रश्नः भविष्यति वेदान्तशास्त्रस्य अनुबन्धचतुष्टयम् अस्माभिः विचारितं
यद अनुबन्धचतुष्टय विचारः कृतः तस्य अनुबन्धचतुष्टयं किं वर्तते? एतद् यद् अनुबन्धचतुष्टयं द्वितीयं विचारितं तस्य अनुबन्धचतुष्टयं किं स्यात्? तृतीयं यद् अनुबन्धचतुष्टयं विचारितं तस्यापि अनुबन्धचतुष्टयं किं स्यात्? एवं तु मूलक्षयकारिणी अनवस्था भविष्यति। अनवस्था दोषः तत्र आनन्त्यदोषो वा भविष्यति। अतएव अनुबन्धचतुष्टयस्य विचारः नैव करणीयः इति पूर्वपक्षी तत्र प्रत्यवतिष्ठते। एते द्वे अपि विप्रतिपत्ति वस्तुतः अनुत्थानोपहते, यतो हि शास्त्र परंपरासु अनुबन्धचतुष्टयं विना शास्त्रं नैव प्रवर्तते इति सिद्धम्। अनुबन्धचतुष्टय विचारे विहिते तत्र महत्त्वं प्रयोजनम् आवश्यकता संबंधः सर्वं ज्ञायते। अधिकारी विचारः अवश्यमेव करणीयः, यतो हि अस्माकं विद्यापरम्परायाम् अनधिकारिणे विद्या नैव देया। सर्वस्याः विद्यायाः प्रतिविद्या कश्चन अधिकारी अवश्यमेव भवेत्। सर्वे सर्वस्मिन् विषये अधिकृताः नैव भवितुमर्हन्ति। सर्वेषाम् अभिरुचिः भिन्ना भवति। यः विशेषज्ञः गुरुर्वर्तते सः अधिकारी विचारं कृत्वैव विद्यां तस्मै दद्यात् इति सर्वत्र अस्माकं धर्मशास्त्रे प्रतिपादितं यत् विद्या ब्रह्माणम् आह ब्राह्मणं प्राह यद् अनर्हाय अहं नैव देया, अन्यथा महान् अनर्थः स्यात्। एवं विधानि वचनानि धर्मशास्त्रेषु वर्तन्ते। अतएव अनुबन्धचतुष्टय विचारः नैव करणीयः इति, तस्य तेन किमपि न सिद्ध्येत इति या आपत्तिः उत्थापिता सा तु नैव सृष्यति। द्वितीया या आपत्तिः, द्वितीया या विप्रतिपत्तिः उत्थापिता यद् एकस्य अनुबन्धचतुष्टयस्य विचारे अस्य विचारस्य पुनः अनुबन्धचतुष्टयं किम्, और तस्य पुनः अनुबन्धचतुष्टय विचारस्य पुनः अनुबन्धचतुष्टयं किम् इति श्रृङ्खला भविष्यति। तेन अनवस्था अनन्त्यं वा स्यात्। इयमपि विप्रतिपत्तिः अनुत्थानोपहता, यतो हि एकस्मिन् अनुबन्धचतुष्टय विचारे एव अनुबन्धचतुष्टयस्य विचारः पर्यवसितः। तत्रैव पुनः अनुबन्धचतुष्टयं किम् इति विचारस्य आवश्यकता उत्थिता एव न स्यात् इति अनुत्थानोपहतत्वं तत्र वर्तते इति कृत्वा पूर्वपक्षिणः मतं नैव श्लिष्यति इति। इदानीं च अनुबन्धचतुष्टयस्य ये विनियोगाः अस्माकं शास्त्रपरम्परायाम् अस्माभिः विलोक्यन्ते तान् आधारीकृत्य अनुबन्धचतुष्टयस्य वर्गीकरणमपि पुनः अस्माभिः किं कर्तुं शक्यते इति विचारः क्रियते। एतादृशः विचारः मया अन्यत्र क्वचित् नैव दृष्टः। मयैव उद्भावितः स्यात् इत्यपि वक्तुं शक्यते। प्रतिपाद्यदृष्ट्या अनुबन्धचतुष्टयस्य वैविध्यम् अस्माभिः स्वीकर्तुं शक्यते। प्रतिपाद्यदृष्ट्या विषयदृष्ट्या वा अस्य शास्त्रस्य विषयः कः, तं विषयम् अपेक्ष्य द्विविधम् अनुबन्धचतुष्टयं भवितुमर्हति। सामान्यम् अनुबन्धचतुष्टयम् और विशिष्टम् अनुबन्धचतुष्टयम् इति सामान्यविशेषभेदेन द्विधा प्रतिपाद्यदृष्ट्या अनुबन्धचतुष्टयं विभिद्यते। सामान्यम् अनुबन्धचतुष्टयं साधारणतया सर्वस्याः परम्परायाः, तस्य शास्त्रस्य सर्वस्याः परम्परायाः अनुबन्धचतुष्टयं सामान्यम् अनुबन्धचतुष्टयम्, और तस्यां शास्त्रपरम्परायां केनचित् ग्रन्थकर्त्रा ग्रन्थः कश्चन प्रणीयते, केनचित् प्रकरणविशेषमाश्रित्य व्याख्यानं दीयते, तो तस्य ग्रन्थस्य तस्य व्याख्यानस्य वा विशिष्टम् अनुबन्धचतुष्टयं किमपि भवति वा न वा इति विचारः, विशेषम् अनुबन्धचतुष्टयं तस्य किं स्यात् इति विचारोऽपि करणीयः। क्वचित् क्वचित् सर्वस्याः शास्त्रपरम्परायाः सामान्यतया अनुबन्धचतुष्टयम् एकं भवति। ग्रन्थविशेषस्य तस्यामेव परम्परायां यः ग्रन्थः प्रणीतः तस्यामेव परम्परायां मया किमपि व्याख्यानं दीयते, तस्य अनुबन्धचतुष्टयं पृथक् विशिष्टं वा भवितुमर्हति इति। सामान्यम् अनुबन्धचतुष्टयं विशिष्टम् अनुबन्धचतुष्टयम् इति द्विधा
प्रतिपाद्य दृष्ट्या अनुबंध चतुष्टयस्य भेदौ भवितुम् अर्हतः। उदाहरणमपि तत्र अहं दातुं शक्नोमि। वेदान्तसारमधिकृत्य वा नाट्यशास्त्रमधिकृत्य वा ये ग्रन्थाः मीमांसाग्रन्थाः वा सन्ति तान् अधिकृत्य उदाहर्तुं शक्यते। शैलीदृष्ट्यापि दैविध्यं प्रतिपादयितुं शक्यते। प्रतिपादनरीतिः का? अनुबन्धचतुष्टयं साक्षात् प्रतिपादितम्। अस्य शास्त्रस्य अयम् ईदृशः अधिकारी यस्मिन् जिज्ञासा स्यात्, यस्य अभिनिवेशः स्यात्, यः चतुरो वेदान् अधीत्य निपुणः संजातः वेदादिषु शास्त्रेषु, एतादृशः अधिकारी अपेक्ष्यते। इति अधिकारी विचारः कस्मिंश्चित् ग्रन्थे यदि क्रियते साक्षात् अधिकारिणः अर्हताः प्रतिपाद्यन्ते इति साक्षात् प्रतिपादनम्। एवं विषयस्यापि साक्षात् प्रतिपादनम्। अस्य मम ग्रन्थस्य अयं विषयः वर्तते, अथवा अस्य समग्रायाः वेदान्तपरम्परायाः विषयः अयं वर्तते यद् ब्रह्मजीवयोरैक्यम् इति अद्वैततत्त्वस्य प्रतिपादनम् अस्याः वेदान्तशास्त्रपरम्परायाः विषयः वर्तते। स एव विषयः यदि वेदान्तस्य कस्मिंश्चित् ग्रन्थेऽपि स्वीक्रियते तर्हि सामान्यतया सर्वस्याः परम्परायाः यः विषयः स एव विषयः ग्रन्थविशेषस्यापि वर्तते इति वक्तुं शक्यते। किन्तु ग्रन्थविशेषस्य विषयः पृथगपि भवितुमर्हति। वेदान्तस्य अन्येभ्यः शास्त्रेभ्यः सम्बन्धः कीदृशः, भेदः कीदृशः इति विषयम् अवलम्ब्य यदि कश्चन ग्रन्थः प्रणीयते तर्हि अन्येभ्यः शास्त्रेभ्यः वेदान्तशास्त्रस्य अन्तःसम्बन्धः इति विषयः वर्तते। इति विषयस्य भेदः तत्र स्यात्। एवम् अधिकारिणोऽपि भेदः स्यात्, प्रयोजनस्यापि भेदः स्यात्, सम्बन्धस्यापि भेदः स्यात्। इति विशिष्टं तत्र अनुबन्धचतुष्टयं स्यात्। सामान्यविशिष्टभेदेन प्रतिपाद्यदृष्ट्या भेदद्वयं भवति। एवमेव रीतिदृष्ट्या प्रतिपादनशैलीदृष्ट्यापि भेदद्वयं भवति। साक्षात् शब्दशः कंठतः वा अनुबन्धचतुष्टयम् उच्यते इति एका रीतिः, परोक्षतया च उच्यते। प्रायशः शास्त्रपरम्परायां साक्षात् प्रतिपादनम् अनुबन्धचतुष्टयस्य चतुर्णां पदार्थानां नैव विधीयते। क्वचित् कस्मिंश्चित् शास्त्रे अनुबन्धचतुष्टयं साक्षात् अभिधया उक्तं, किन्तु प्रायशः शास्त्रेषु अनुबन्धचतुष्टयस्य प्रतिपादनं साक्षात् अभिधया वा कंठतो वा न क्रियते, परोक्षतया प्रतिपाद्यते। परोक्षप्रिया वै देवाः। परोक्षतया यत् प्रतिपाद्यते तस्य मनोहारिता भवति, तस्य हृदयङ्गमत्वं भवति इति शास्त्राणाम् इयं शैली। सर्वस्मिन् शास्त्रे अनुबन्धचतुष्टय विचारस्तु भवति। क्वचित् साक्षात् भवति, क्वचित् परोक्षतया भवति इति द्विधा शैली अनुबन्धचतुष्टय प्रतिपादनस्य भवति। किन्तु सर्वत्र अनुबन्धचतुष्टयं महीयते। सर्वत्र तस्य विनियोगः, तस्य आवश्यकता, उपादेयता वा भवति। इदानीं ग्रन्थविशेषम् आश्रित्य अत्र अनुबन्धचतुष्टय विचारः कीदृशः कृतः इति विवेचनम् अहं करिष्यामि। अस्मिन् अवसरे अत्रैव विरामः भवतु। सर्वेभ्यो धन्यवादाः। नमो नमः।